ॐ नमाद्यायै शृणु वत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलम्। यः पठेत् सततं वक्त्रासव विष्णुवल्लभः। मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। ॐ नमः आद्याय शृणु वत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलम्। यः पठेत् सततं भक्त्या स एव विष्णुवल्लभः। मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। ॐ नमः आद्याय। ओमासौ बन्धनान् मुक्तिविप्रवक्त्राच्छ्रुतं यदि। श्रुतवत्सा जीववत्सा षण्णासं श्रवणं यदि। ॐ नमः आद्याय। नौकायां सङ्कटे युद्धे पठनाज्जयमाप्नुयात्। लिखित्वा स्थापयेद्गेहे नादिचोरभयं क्वचित्। ॐ नमः आद्याय। राजस्थाने जैनित्यं प्रसन्ना सर्वदेवता। ॐ नमः आद्याय। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला। इन्द्राणी अमरावत्यामम्बिका वरुणाले। यमालये कालरूपा कुबेर भवने शुभा। महानन्दाग्निकोणे च वायव्यां मृगवाहिनी। नैऋत्यां रक्तदन्ता च ऐशान्यां शूलधारिणी। ॐ नमः आद्याय। पाताले वैष्णवी रूपा सिंहले देवमोहिनी। सुरसा च मणिद्वीपे लङ्कायां भद्रकालिका। ॐ नमः आद्याय। रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे। विरजा औद्रदेशे च कामाक्ष्या नीलपर्वते। ॐ नमः आद्याय। ज्ञानिकैवं गदेशे च अयोध्यायां महेश्वरी। वाराणस्यामन्नपूर्णा गया क्षेत्रे गयेश्वरी। कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा। द्वारकायां महामाया मथुरायां महेश्वरी। ॐ नमः आद्याय। क्षुधा त्वं सर्वभूतानां वेला त्वं सागरस्य च। नवमी शुक्लपक्षस्य कृष्णसैकादशी परा। ॐ नमः आद्याय। दक्षसा दुहिता देवी दक्षयज्ञविनाशिनी। रामस्य जनकी त्वं हि रावणध्वंसकारिणी। ॐ नमः आद्याय। चण्डमुण्डवधे देवी रक्तबीजविनाशिनी। निशुम्भशुम्भमथिनी मधुकैटभघातिनी। ॐ नमः आद्याय। विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा। आद्यास्तवमिमं पुण्यं यः पठेत् सतपं नरः। सर्वज्वरभयं न स्यात् सर्वव्याधिविनाशनम्। कोटितीर्थफलं तस्य लभते नात्र संशयः। ॐ नमः आद्याय। जया मे चाग्रतः पातु विजया पातु पृष्ठतः। नारायणि शीर्षदेशे सर्वांगे सिंहवाहिनी। शिवदूती उग्रचण्डा भृत्यंगे परमेश्वरी। विशालाक्षी महामाया कौमारी संखिनी शिवा। ॐ नमः आद्याय। चक्रिणी जयधात्री चरणतारण प्रिया। दुर्गा जयंती काली च भद्रकाली महोदरी। नारसिंही च वाराही सिद्धिदात्री सुखप्रदा। भयंकरी महरौद्री महाभय विनाशिनी। ॐ नमः आद्याय। इति ब्रह्मयामले ब्रह्मनारदसंवादे आद्यास्तोत्रं समाप्तम्। ॐ नमः।